ओंकारोबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं षष्ठस्कन्ध एकादशोऽध्यायः। वृत्रासुरर वीरवाणी ओ भगवत प्राप्ति। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। श्रीशुक उवाच तो एवं संसतो धर्मं वचः पत्युरचेतसः नैवागृह्णन् भयत्रस्ताः पलायनपरानृप। विसृज्यमाणां पृतनाम् असुरीमसुरर्षभ कालानुकूलस्त्रीदशैः काल्यमानम् अनाथवत्। दृष्ट्या तप्यतसंक्रुद्धः इन्द्रशत्रुरमर्षितः तानि वार्योजसा राजन् निर्वत्स्योर्जोमुवाचः। किं वा उच्चरितै मातुर्धावद्भिः पृष्ठतो हतैः न हि भीतवधः श्लाघ्यो न स्वर्गः सुरमानिनाम्। यदीव प्रधने श्रद्धा सारम्भा क्षुल्लका हृदि अग्रे तिष्ठतमात्रं मे न चेद्ग्राम्यसुखे स्पृहा। एवं सुरगणान् क्रुद्धो भाषयन् वपुषा रिपुन् व्यनदत् सुमहाप्राणो येन लोका विचेतसः। तेन देवगणाः सर्वे वृत्रविस्फोटनेन वै निपेतुर्मूर्छिता भूमौ
यथैवासनेन हताः ममर्तपद्भ्यां सुरसैन्यमातुरं निमीलिताख्यं रणरङ्गदुर्मद गां कम्पयन् उद्युतशूल ओजसा नालम्बनं जुतपतिर्जतोन्मदः विलोक्य तं वज्रधरोद्यमर्षितः स्वशत्रवेभिद्रवते महागणां चिक्षेपतामापततिं सुदुः सहां जगाह वामेन करेण लीलया स इन्द्रशत्रुः कुपितो भृशं तया महेन्द्रवाहं गदोऽग्रविक्रमः जघान कुम्भस्थलोन्नदन्मृधे तत्कर्म सर्वे समपूजयन् नृपः ऐरावतवृत्रगदाभिमृष्टो विघूर्णितोद्रिः कुलिशाहतो यथा अपाशरद्भिन्नमुखः सहेन्द्रो मुञ्चन् स्तुक्सप्तधनुर्भृशार्दः न सन्नबाहाय विसर्णचेतसे प्राञ्जुक्तभूय सगदां महात्मा इन्द्रो मृतश्चन्द्रीकराभिमर्श वितव्यतक्षत बाहुवतस्ते स तं नृपेन्द्राहवकाम्यया रिपुं वज्रायुधं भ्रातृहणं विलोक्य स्मरंश्च तत्कर्मनुशंसमः शोकेन मोहेन असञ्जगाद वृत्र उवाच दृष्ट्या भवान् मे समवस्थितो रिपु यो ब्रह्मः गुरुः भ्रातृः च दृष्ट्या नृणोद्याहम सत्तमत्वया मत्शूलनिर्भिन्नधृताचिरात् जो न अग्रजास्त्मो गुरोरपापस्य च दीक्षितस्य विश्रभ्य खड्गेन शिरांस्य पृच्छत् पशुरिवाक ऋणः स्वर्गकामः श्रीदयाकीर्तिर्भिरुजञ्झिततां त्वां स्वकर्मणा पुरुषादश्च गर्ह्यं कृष्णेन मत्शूलविभिन्नदेहम् अस्पृष्टबह्निं समदन्ति वृद्धा अन्येनुजे त्वेहनुशंसमज्ञा ये द्वितीयतास्त्रा प्रहरन्ति मह्यं तैर्भूतनाथान् सगणान् निशात त्रिशूलनिर्भिन्नगणैर्जजामि अथो हरे मे कुलिशेन वीर हर्ता प्रमत्थैव शिरो यदिह तत्रानृढो भूतबलिं विधाय मनस्विनां पादरजः प्रपत्स्ये सुरेश कस्मान्न हिनोऽसि भद्रं पुरःस्थिते वैरिणिमयोमुग्धं मां संशयिष्ठा नवदेव भद्रं स्यान्निष्फलं कृपाणर्थेव जाज्ञाम् नन्वेष भद्रस्तव सक्रतेजसा हरिर्दधस्ति चेस्तपसा च तेजितः तेनैव शत्रुं जहि विष्णुजन्वितो जतो हरिर्विजयः श्रीर्गुणास्ततः अहं समाधाय मनोजतः सङ्कर्षणचरणारविन्दे तद्वज्रं रङ्गोलृतुग्राम्यपाशो गतिं मुनिर्जाम्यपि द्वविद्धलोकः पुंसां क्रीडैकान्तधियां सुकानां याः सम्पदो दिवि भूमौ रसायां न रातिजद्वेष उद्वेगाधि मदः फलिर्व्यसनं सम्प्रयासः त्रैवर्गिकाया सविघातमस्मत् पतिर्विधत्ते पुरुषस्य शक्र ततो नुमेयो भगवत्प्रसादो जो दुर्लभो किञ्चन गोचरन्नै अहं हरे तव पादैकमूल दासानुदासो भवतास्मि भूयः मनः स्मरेता सुपतिर्गुणांस्ते गृणीत वाक्कर्म करोतु कायः न नाकपृष्ठं न च पारमिष्ठ्यं न सार्वभौमं न रसाधिपत्यं न योगसिद्धर अपुनर्भवं वा समञ्जसत्वाविरहयकाङ्क्षे अजातपक्षा इव मातरं खगा स्तन्यं यथा वत्सतराः कृदार्ताः प्रियं प्रियेव विषितं विसर्णा मनोरविन्दाख्य दिदृक्ष्यते त्वाम् ममोत्तमश्लोकजनैः सख्यं
संसारचक्रे भ्रमतः स्वकर्मभिः तन्मायया आत्मजदारगेः स्वासक्तचित्तस्य न नाथ भूयात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे वृत्रस्येन्द्रोपदेशो नाम 11 अध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धं अशुद्धं वा ममत्वशो न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।